पदे। हर हर महादेव। हरिः ॐ गणानान्द्वा गणपतिगुं हवामहे, प्रियानान्द्वा प्रियपतिगुं हवामहे, निधीनान्द्वा निधिपतिगुं हवामहे। वसो मम आहमजान् गर्भधमाध्वमजासि गर्भधं मा गायत्री त्रिषु जगति अनुष्टुपं व्यासः बृहत्तुष्णिहा ककुप्सूचीभिः शम्यन्त्वाधिपदाया चतुष्पदा त्रिपदाया च षट्पदाः विच्छन्दाया सछन्दाः सूचीभिः शम्यन्तु त्वा सहस्तो माः सा छन्दस आवृतः स प्रमारिकया सुप्तदैव्याः पूर्वे खां पन्था मनुदिशधीरा अन्वालेभिरेरदयो नरस्मिन्न यजाकृतो दूरमुदैर्देवन् तद् सुप्तसुतैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्णपसो मणिकिनो यज्ञे कृणवन्त विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जज्ञादायते शब्दहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् वृचः सामयजो गुं यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चितकुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्वा निवशन्मनुष्याने नियते विश्वभिर्वाजिनैव हृत्प्रतिसंयदरिञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओं मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादसभूमिगुं सर्वतस्पृत्वा ददिशदशाङ्गुलं पुरु क एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उदामिततु शेषानो यदन्नेनातिरोहति एतावानस महिमातो जायांश पूरुकः पादो स विश्वाभूतान् त्रिपादसामृतं दिवि त्रिपादो दधित्पुरुकः पादोऽसि यावत् पुनः ततो विषङ्ग्रामत्साशना नशनेयभि ततो विराट जायत विराजो वदि पूरुकः स जातो वद्यर्जत पश्चात् भूमिमतो पुरः तस्मादग्ना सर्वहुतः समृतं मृगदाज्यम्ब पशूंस्ताञ्चक्रे वायव्यानारण्य ग्राम्याञ्च ये तस्मादग्ना सर्वहुतरिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद् यजु तस्मादजायत तस्मात् स्व अजायन्त जीके क्षोभया दतः गावो अजग्निरे तस्मात् तस्मात् जाता अजावयः तं यज्ञं वरेकि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकयशे यत्पुरुखं व्यदधुः कथिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरोपाद उच्येते ब्राह्मणो समुखमासीत् बाहुराजन्यः कृतः ऊरू तदसिद्वैषः पद्भ्यागुं शूद्रो वजायत चन्द्रमा मनसो जातयक्षोः सूर्यो वजायत श्रोत्राद् वायुज प्राण च मुखादग्निरजायत नाम्या आसीदन्तरिचकुं शिष्णो दौः समवर्तत पद्भ्यां भूमिदिशा श्रोत्राद्दा लोकाकल्पयन्न यत्पुरुषेण विखादेवायगमतन्पद वसन्तोऽस्यासीदाजं ग्रीक्महाशरदविदास्यासन् परिदयश्रीः सप्तसमिदः कृताः देवा यद्ग्रन्थन्वान् अवदनन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्मान् प्रतिमान्यासन्न तेहनाकं महिमानः सचन्द्रत्र पूर्वे साध्याः सन्ति देवाः पद्भ्यः समृतः पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे दशतुषा विदधद्रूपमे कृतन्मर्तसदेव त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वा मृत्युमेति नान्यः पन्था विदते यनाय प्रजापतिचरति गर्भे अन्तरजायमानो बहुधा विजायते दशयोनिं परिपशन् विधीरास् तस्मिन् तत् भुवनानि विश्वाजो देवेभ्यातपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मय रुजं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न स्वैवं ब्राह्मणो विद्यातस्य देवासन्नवसे श्रीशते लक्ष्मी च भग्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमशुनं व्याप्तं यज्ञन्निकानामुम्मैकान सर्वलोकं मैकान। हरि ओम् आशोषिशानो विकवो न भीमोघनागनः क्षोभणचकणीनां सङ्क्रन्दनो निमिक एकविराजतपुंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिकेन जिष्णाद्युत्कारेण दुश्चवनेन धिषुणा तदिन्द्रेण जातसादं युधो नर एकवचेन विष्णा सैकवस्तैः सनिकङ्गिभिर्वशेषकुंसदासयुध। इन्द्रो गणेन सगुं सृजयित सोमपबाहुश्रुतग्रधन्वा प्रतीदाभिरस्ता बृहस्पते परिधीय रथेन रक्षोहामित्राङ्गपबाधमाना प्रभञ्जन्सेना भ्रमणो युधाय च नस्माकमे विद्यारथारथानां बलविज्ञास्तवीरः प्रवीरा सहस्वन्वाजिसहमानुग्रह अविवीरो अविसत्वा सहोजा जैत्रमिन्द्रतमाधैश्रगोविद गोत्रभिदं गोविदं वज्रमाहुञ्जयनमन्मप्रणन्दमोजसा इमगुंसजाता अनुवीरय तदमिन्द्रगुंसकायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा दयो वीरशतमन्युरिन्द्रः दुज्जवनः प्रीतनाघारितस्माक गगुंसेनावतु प्रयुषु अन्ध्रासानेता बृहस्पतिदक्षिणा यज्ञः पुर हेतु सोमः देवसेनानभयन्तीना जयन्तीना मरुतो जन्तग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतगुं शरदौग्रह्म महामनसां भवनच्यवनां घो देवानां जयतामुदस्ताद ओ धरकय भगवानुदानुसद्वानां मामकामनां मनागुंसि उद्वितहन्वाजिनां वाजिनानुद्रधाना जयन्त आना जयन्ता यन्तु गोगास्माकमिन्द्रः समृधे कुतुजस्माकं या एकवता जयन्तु अस्माकं वीरा उदरे भवन्तस्मान् उदयव अवदावेगु अमिखाञ्चितं प्रतिलोभयन्ति गृणाङ्गन अववे परेहि अभिप्रेहि निधरित्सोषौगेरन्धेनाथमृता तमसा सजन्ताम् अवशिषा परापदरव्ये ब्रह्मसगुंशिरे गच्छामिन्द्रं प्रपदस्व मामिकाञ्चनो जिगः प्रेता जयता नर इन्द्रो वर्षं यच्छतु उग्रावा सन्तु भावो न धृषा यथा सदा असौ यासेन मरुदा परे कामभैति न ओजसस्पार्धमान ताङ्गोदतं सा भतेदान यथामि अन्योन्यन्न जानन्न यत्र बाणा कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरतिथिः शर्म यच्छतु विश्वाहा शर्म यच्छतु वर्माणि देवर्मणा जातयामि स्तोमस्वाराजमतेनानुवस्ताम पुरोर्वर्यो वरुणजे गृहन्तो जयन्तानुदेवा मदन्तु हरि ओम बिभ्राट् बृहद्विपतो सौम्यं मद्वायु ददज्ञा यदज्ञापदविवृतं वादशूतो वीरसतिमना प्रजाः बुभोघा पुरधा विराजति उदितञ्जातवेद सन्देवमन्तिकेतवादिशे विश्वाय सूयं येनापावकाक्षषा पूर्णञ्जनान् आनुदं वरुण पशसि देवावध्युरि आगतं रथेन सूर्यतुजा मध्वयं सुमञ्जादिद्धं रत्नायेन यं वेन चित्रं देवानां नमना पूर्वधा विश्वधे मदा जेषुदादिं परिगतुं सर्विदं प्रतीचिनं प्रजनन्दो हसेधोनिमा शून्ययन्तमनुया सुवर्धसे अयं वेन ज्योतिर्पृश्निगर्भा ज्योतिरजरायुरस्वाभिमान इमपाकुं सङ्गमे सूर्यशशिशून्यप्रभाभि मतिभिर्यन्ति चित्रं देवानमुदगान्धनिकं चक्षुर्मित्रस्वरुणस्याग्नेः आप्याद्यापृथिवी अन्तरिक्षकुं सूर्य आत्मा जगदसुखश्च यान ईडाभिर्वतेषु विश्वानरासविता देव हेतु अपि यदा जुवानो मसदानो विश्वजङ्गदपि पृथिवे वनीकायदकच्च वेदहन्नुदगा अभिसूर्य सर्वन्तरिन्द्रदेवशे तरणैर्विशुदशतो ज्योति स्मृति सूर्य विश्वमाभासि रोचनं मत्ता सूर्यस्य देवत्वन्दन्महे मत्वं मध्याकर्त्वा विदतपुंसञ्जभार यदेदायुधहरिदा सदसाद्रात्र नेद्रीवासधनुदेशिमस्मै धन्मितस्य वरुणस्याभिचक्रे सूर्यो रूपं कृणोते दुर्वस्ते अनन्तामन्यदुषदस्य भाजकृण्णमद्धरन्ति धरति धरिता संभरन्ति भटमहाङ्गसि सूर्यपटादिति महाङ्गसि मस्ते सतो महिमा मनसदा देव महाङ्गसि भट सूर्यस्रवसा महाङ्गसि सद्रा देव महाङ्गसि मन्नः देव नम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् सायन्त इव सूर्यं विश्वेन्द्रस्य भजता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देव उदिता सूर्यस्य निरजगुंहिसा विपृता निरवध्याद तन्नो मितो वरुणो महामामदधिः सिन्धु पृथिवी उदद्युः आकृष्णेन सा वर्तमानो निवेशन्नमतञ्जरण्येन सवितारथेन देवो याति भुवनानि पश्यन् हरि ओम नमस्ते रुद्रमन्यव उदोदैकवे नमः भावभ्यामुद्दै नमः याते रुद्राशिवतुनरघोरा पापकाशिनी तया नतन्वासन्तमया कृषन्दाभि चाकशीयामि कुङ्कृषन्तस्य पृगशिवाङ्कृताङ्कुरिवाङ् शिवेन वयसाद्वा कृषा च वदामसि यदा न सर्वमि जगदक्षमकुंसुमनासा देवोच देवता प्रतिमो देव्योऽभिषक अहिं सर्वान् जमयं सर्वाज यादु धान्योदरा जीपरासु असौ यताम्र अरुण उदपप्रसुमङ्गलः ये जैन गुंदा अभिदो दिक्षुषिदा सहस्रोभिकगुं हेडैमसौ यो वसपति निरग्रीवो विलोदयुतेन गोपादृशन्नुदर। नमोऽस्तु नीलग्रीवाय सहस्राख्यां मीडुगतो येषुदानुं देभ्यो ग्रं नमः ब्रह्मञ्चधनुमनाथ उयोरार्धोज्यामयाचते हस्तैकवापराधा भागो भविजन्दनुकपर्दनो शल्यो बाणवाङ्गुतानेशनस्य ऐकवापुरसनगङ्गदेः जाते हे दे मीडुष्टमहते बबोधे धनुते अस्मान् परिभुजा परिदे धन्मनो हेतिरस्मान् रक्तो विशुधा अतो य एकुदसवारे अस्मन् नैरेदम् आवदत धनुषकुंसहस्राशदे कुदिरिशल्यानां मुखा शिवो सुमना भव नमदायुधायानाधिष्णभ्यामुदितेन वभाभ्यं धर्मधर्मणे मानो महान्तमुतो मानोर्वकं मानौषन्तमुदा मानौषितं मानोपदिपितरं मोदमाद्रं मानप्रियस्तन्व रुद्ररिरिका मानसोकेतने मानायुकि मानो गोकु मानुष्वे गुरिरिका मानो वीरान्तर्भामिनोपतिराभिकमन्दा सतमित्वा हवामहे नमो सेनानि दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमाशस्पिञ्जराय द्वेकी मदे पतीनायां पतये नमो नमो हरिकेशायोपवेतेन पुष्टानां पतये नमो नमो पुरुषाय व्याधिन्यन्नानां पतये नमो नमो वस्य हैते जगदां पतये नमो नमो रुद्राय दायिन चित्राणां पतये नमो नमः सूदाय देवनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमः भुन्दये वार्यवसुदाय गिरीणां पतये नमो मन्त्रिणे वार्याय यक्षाणां पतये नमो नमः उच्चैर्घोकाय ग्रन्थे पत्तीनां पतये नमो नमः कृष्णाय दया धावते सुत्वानां पतये नमो नमः सामानाय नभ्याधिनभ्याधिनीनां पतये नमो नमो गङ्गणे ककुबाय चेनानां पतये नमो नमो निचेरवे परिचाराय अरण्यानां पतये नमो नमो वञ्चते परिमञ्जसायूनां पतये नमो नमो निगङ्गणे मते शरणं पतये नमो नमः श्रीका येभ्यो जगामुदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यो अविकृतां पतये नमः नम गुणे नम उष्णीकिने गिरिजाय कुलुञ्चानां पदे नमो नमः गोमद्भ्यो धन्वायिभ्य च वो नमो नमः आतन्वानेभ्यः प्रतिदानानेभ्य च वो नमो नमः आयजद्भ्यो सभ्य च वो नमो नमो सद्भ्यो विद्यद्भ्य च वो नमो नमः स्वद्भ्यो जागृद्भ्य च वो नमो नमः शयानेभ्य आसिनेभ्य च वो नमो नमो नमस्तिष्ठद्भ्यो धावद्भ्य च वो नमो नमः सभाभ्यः सभापतिभ्य च वो नमो नमः श्वेभ्यो अश्वपतिभ्य च वो नमो नमो अव्याधिनेभ्यो विद्यन्तिभ्य च वो नमो नमो उग्णाभ्यः त्रिविकुंहतिभ्यः च वो नमो नमो गणेभ्यो गणपतिभ्य च वो नमो नमो व्रातेभ्यो व्रातपतिभ्य च वो नमो नमः कृषेभ्यो कृषपतिभ्य च वो नमो नमो वीरोभ्येभ्यो वशुरूपेभ्य च वो नमो नमः सभाभ्यः सेनाभ्यः सेनानिभ्य च वो नमो नमो रथेभ्यो रथेभ्य च वो नमो नमो श्रुतिभ्य संगृतेभ्य च वो नमो नमो अभ्यो अर्वकेभ्य च वो नमः नमः सखेभ्यो वरकारेभ्य च वो नमो नमः कलालेभ्यो कुलालेभ्यो कर्मालेभ्य च वो नमो निकादेभ्यः वञ्जिष्ठेभ्य च वो नमो नमः शुभेनेभ्यो मृगैभ्य च वो नमो नमः शभ्यः शोभतेभ्य च वो नमो नमो वायुरुद्राय च नमः शर्वाय पशुपतये च नमो नीलग्रीवाय च नमः कवर्दिने च व्युतकेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरिशयाय च विविष्टाय च नमो मेढुचमाय च गुमते च नमो रस्वाय च वामनाय च नमो व्रियते च वर्गीयसे च नमो वृद्ध्याय च समृद्धे च नमो अग्न्याय च प्रथमाय च नमो वासवे च चीराय च नमः शीघ्राय ऋषिभ्याय च नमः उर्माय च वत्सन्याय च नमो नादेय च द्विभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मधिमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिधर्याय च नमो याम्याय च क्षम्याय च नमः श्लोक्याय च वत्सन्याय च नमः ऊर्वर्याय च कल्याय च नमः शोभन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुकेणाय च आशुरधाय च नमः शूराय च वेन च नमो नमः विल्मिने च कवचने च नमोर्मिणे च वरुधिने च नमः सुधाय च सुतसेनाय च नमो धुन्धुभ्याय च अनन्याय च नमो धिष्णवे च ब्रह्मशाय च नमो निखङ्गिने च कूतिमते च नमः दीक्षणे वे च धने च नमः स्वाध्याय च स्वधन्वने च नमः सुत्याय च पत्याय च नमः काज्याय च निभ्याय च नमः गुल्याय च सरस्याय च नमो नाधेयाय च वशन्त्याय च नमः गूप्याय च वड्याय च नमो विद्याय च नादाभ्याय च नमो विघ्याय च विदिताय च नमो वर्षाय च वर्षाय च नमो वाद्याय च रेष्वाय च नमो वासव्याय च वासुभाय च नमः सोमाय च रुद्राय च नमः ताम्राय च चारुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्द्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः धाराय च नमः शम्भवाय च मयोभाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः नमः भार्याय च वार्याय च नमः प्रधरणाय च धरणाय च नमः दीर्घ्याय च कुल्याय च नमः षष्भ्याय च वेन्याय च नमः सुगत्याय च प्रवय्याय च नमः कुञ्जिलाय जयनाय च नमः कवर्दिने च पुलस्तये च नमः हिरण्याय च प्रपद्याय च नमो वज्राय च घोषाय च नमः कल्प्याय च गेयाय च नमो वर्ध्याय च नमः वेश्वाय च नमः घाट्याय च वरिष्ठाय च नमः शुष्क्याय। दरिद्या जन्म पाकुंस व्याज रयस्या जन्मोलोप्या चोलभ्या जन्म उर्व्याज सूर्व्या जन्म पर्णाय च पर्णजदा जन्म उद्गुर्माणा च विघ्नते जन्म आगितते च पगितते जन्म योगिभ्यो धन्वभ्यो च नमो वहगिरिकेभ्यो देवानन्देभ्यो नमो वज्रद्गेभ्यो नमो वज्रद्गेभ्यो नमः आनिरतेभ्यः द्रापयान्दासस्पते दरिद्रलोहित आजाम्रजानां मेघां पशूनां मा भैर्मा रुग्मोचन किञ्चन मामद इमा दुर्दासवसपकृतिन च वीराय प्रपरामहे मतिः यदाशमशद्वीपदे चतुष्पदे विष्णुं कृष्णं क्रमे स्मरणातुरं मया ते रुद्रशिव तनो शिव विश्वाः वेगजी शिव रुद्रस वेगजी तया नो मृडजीवसे पानिनो रजहेते वृणक्तो परित्वशेषस्य दुर्मतिरगायो अवस्थि रामगवस्वतनु अवस्थि रामगवद्वस्तनुष्व मीडोषतोकातनयाय मृडा मीडोषमशिवतमा शिवो नासुमना भव परमे वृज आयुधन्निधाय कृत्यं वसान आचरापिनागभिवृदागहि वेक्के द्रवेलोहितनमस्तु भगवयासहस्रगुहेतया नस्मन्नपदन्ताः सहस्राणि सहस्र शोभावसवहेतयासाशामि जानो भगवपराचिरमुखसङ्ख्याता सहस्राणि रुद्रादि भूम्याम एकाग्निव धन्वान् तन्मसि अस्मिन्नमाद्यर्णवे अन्तरिक्षे भवादेकं सयूजनेव धन्वान् तन्मसि नीलग्रीवाशिति घण्टादिवा गुमुद्रा विश्वपश्यदाः एकं सयूजनेव धन्वान् तन्मसि नीलग्रीवाशिति घण्टाशरवाद क्षमाचरात् एकं सयूजनेव धन्वान् तन्मसि ये वृक्षेष्वस्मिञ्जरा नीलग्रीवा विलोहिताः एकं सहस्रयूजनेव धन्वान् तन्मसि ये भूतानामधिपतयो विशकासा कपर्दिनतेकं योजनेव धन्वान् तन्मसि देयपदां पतिरक्षय ऐलावृद आयुर्दा देकां योजनेव धन्वान् तमसि ये तीर्थानि पश्यन्ति शिखास्तानि खङ्गिणः एकां योजनेव धन्वान् तमसि ये नेको विद्यन्तु प्रात्रेकपदो जनान्न तेकां योजनेव धन्वान् तमसि य एतावन्त च भूयागुं षष्टिशो रुद्रावितस्थिरे तेकां योजनेव धन्वान् तमसि नमोऽस्तु रुद्रेभ्यो ये देवी ये गाम्बर्कमिकवादेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वाः तेभ्यो नमस्तु तेन वन्तु तेन उडयन्तु तेयन् दिस्मो यज्जनो द्वेष्यमेकाञ्चमिन्द्रः नमोऽस्तु रुद्रेभ्यो ये अन्तरिक्ष्य एकां वादेवदेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वाः तेभ्यो नमस्तु तेन वन्तु तेन उडयन्तु तेयन् दिस्मो यज्जनो द्वेष्यमेकाञ्चमिन्द्रः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां एकमन्यकवः तेभ्यो दश प्राची दशोदीची दशो दश तेभ्यो दश प्राची दश दिश दक्षिणा दश प्रातीची दशोर्दीची दशोर्ध्वाः तेभ्यो तेन वन्तु तेन उडयन्तु तेयन्ति स्मो या जनो द्वे स्थितमेकाञ्चमिन्द्रः हरि ओं भाव वयगुं सोमवर्धे तथा मनसानुगुवृतः प्रजावन्तसेमहि एकतिरुद्रभाग सहस्वास्त्राम्बिकयातञ्जुग स्वाहैकते रुद्रभागकुसे पशुः अवरुद्रमदिमयवदेवन्द्रयम्बकं यथा नो वस्य सहस्रधानाश्रयसहस्रधानो व्यवसायद भेगजमसि भेगजङ्गश्वाय पुरुषाय भेगजं मसुखं मेघाय मेषहि त्रयम्बकं यामे सुगन्धिं पुष्टिवर्धनं उर्वारुकमे बन्धामित्रमुक्षीयमामृतादवरेम्बकं यामे सुगन्धिं प्रतिवेदनं उर्वारुकमे बन्धादितो मुक्षीयमामुदः एतते रुद्रा वसन्तेन परो मुजवदोतिः अवदधन्वापिनाकावसकृतिवास ऐपुंसन्न शिवोतिः त्रयायुगञ्जमदग्नेकशपत्रयायुगं यद्देवेषु त्रयायुग तन्वसु त्रयायुगं शिवो नमासि स्वधीरिते पिता नमस्तु मामाय पुंसे निवर्तयाम्यायुगनाय प्रसन्नाय राय भोगाय सुप्रजाय सुवीर्याय हरि ओम उग्र च भीम च द्वान्त च धुनि च सासवाजवा भियुगवाचे विक्षिपः स्वाहा अग्निकुमरेण शनिकुमर्याग्रेण पशुपतिं कृत्स्नर्येण भयवं यज्ञ सर्वमतदनभ्यमीशानमन्युना महादेववन्दापशभ्येनो ग्रन्थेव मनिषुना वसिष्ठनिहोषिङ्गिनि घोषाभ्याम् उग्रं लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रतेनेन्द्रप्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवसिखण्डः रुद्रसिन्ध्याः वशमिमादेवस्य यगृह्य वर्वस्य मनुष्यो पशुपतेः पुरितलोमभ्यः स्वाहा लोमभ्यः स्वाहा तुजे स्वाहा त्वजे स्वाहा लोहिताय स्वाहा मेधोभ्यः स्वाहा मकुंसेभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा वायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संयासाय स्वाहा वियासाय स्वाहा होदयासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निषृते स्वाहा प्राजिते स्वाहा वेगजाय स्वाहा यमाय स्वाहा स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मध्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा देवपृथिव्याभ्यागुं स्वाहा। हरि ओम वाज च मे प्रसवाच मे प्रयति च मे प्रसीति च मे धीति च मे क्रतु च मे स्वर च मे श्लोक च मे श्रव च मे श्रुति च मे ज्योति च मे स्व च मे यज्ञेन कल्पन्ताम प्राण च मे पान च मे व्यान च मे सू च मे चित्तं च मे आधीतं च मे वाक् च मे मनः च मे चक्षु च मे श्रोतं च मे दक्ष च मे बलं च मे यज्ञेन कल्पन्ताम ओज च मे साच च मे आत्मा च मे तनु च मे शर्म च मे वर्म च मे अङ्गानि च मे अस्थीनि च मे परोगुङ्गि च मे शरीराणि च मे आयु च मे जरा च मे यज्ञेन कल्पन्ताम जैषं च मे आधिपत्यं च मे मन्यो च मे माम च मे अम च मे अम्बा च मे जयमा च मे महिमा च मे वरिमा च मे गरिमा च मे वर्गिमा च मे द्रागिमा च मे वृद्धं च मे वृद्धे च मे यज्ञकल्पन्ताम सज्जं च मे श्रद्धा च मे जगत् च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोद च मे जातं च मे जनिजमानं च मे सूक्तं च मे सुकृतं च मे गणकल्पन्तामृतं च मे अमृतं च मे यक्ष्मं च मे अनामयं च मे जीवातु च मे दीर्घातुं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सुखा च मे सुधनं च मे गणकल्पन्ताम चिन्ता च मे धर्ता च मे क्षेम च मे धृति च मे वैश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूच मे प्रसूच मे क्षीरं च मे लय च मे गणकल्पन्ताम सं च मे मय च मे प्रियं च मे अनुकाम च मे काम च मे शमनज च मे भमग च मे द्रविणं च मे भद्रं च मे श्रेय च मे वसीय च मे यशश्च मे जगणकल्पन्ताम उर्ग च मे सुनिता च मे भय च मे सरस च मे घृतं च मे मधु च मे शक्ति च मे सवीधि च मे कृषे च मे पृष्ठे च मे जयद्रं च मे उद्भिद्य च मे गणकल्पन्ताम राये च मे राये च मे भूषं च मे भूषे च मे विभू च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे अखिलं च मे अन्नं च मे अघृतं च मे गणकल्पन्ताम विद्यं च मे वेदं च मे भूतं च मे भविष्यं च मे सुखं च मे सुवत्यं च मे रिद्धं च मे रिद्धं च मे गृप्तं च मे गृप्तं च मे मदे च मे सुमदे च मे गणकल्पन्ताम व्रिय च मे यवा च मे माघा च मे तिला च मे मुद्गा च मे खलवा च मे प्रियंगवा च मे अणवा च मे जामका च मे निवारा च मे गोधूमा च मे वसूरा च मे जगणकल्पन्ताम अस्मा च मे मृतिका च मे गिरय च मे वरदा च मे सिग्धा च मे वनस्पतिय च मे हिरण्यं च मे श्यामं च मे लोहं च मे सीसं च मे द्रवो च मे जगणकल्पन्ताम अग्नि च मे आप च मे विरोधा च मे ओगधय च मे कृष्णवच्चा च मे कृष्णप अचा च मे ग्राम्या च मे वशव्यारण्या च मे वेदं च मे विधि च मे भूतं च मे भूति च मे यज्ञेन कल्पन्ताम पशु च मे वसति च मे कर्म च मे शक्ति च मे अर्थ च मे हेम च मे इत्या च मे गति च मे यज्ञेन कल्पन्ताम अग्नि च मे इन्द्र च मे सोम च मे इन्द्र च मे सविता च मे इंद्र च मे सरस्वती च मे इंद्र च मे भूगा च मे इंद्र च मे बृहस्पति च मे इंद्र च मे यज्ञेन कल्पन्ताम मित्र च मे इंद्र च मे वरुण च मे इंद्र च मे दादा च मे इंद्र च मे त्वष्टा च मे इंद्र च मे मर्द च मे इंद्र च मे वैश्वे च मे देवा इंद्र च मे यज्ञेन कल्पन्ताम पृथिवी च मे इंद्र च मे अंतरिक्षं च मे इंद्र च मे देव च मे इंद्र च मे समाज च मे इंद्र च मे नक्षत्राणि च मे इंद्र च मे दिशा च मे इंद्र च मे गणकल्पन्ताम आगुंशु च मे रश्मि च मे दाभ्या च मे अधिपते च मे उपागुंश मे अंतर्याम च मे इंद्रवायव च मे इन्द्र वरुण च मे अश्विन च मे प्रतिप्रदान च मे शुक्र आचमन्ति च मे गणकल्पन्ताम ग्रहण च मे वैश्वदेव च मे विद्रोह च मे वैश्वानर च मे इन्द्राग्ना च मे महावैश्वदेव च मे मरुत्वतीया च मे निष्केवल्य च मे सावित्र च मे सारस्वत च मे वाग्देवत च मे हारियोजन च मे गणकल्पन्ताम रुज च मे जमसा च मे वायव्यानि च मे द्रोणकलश च मे ग्रावाण च मे धिगावने च मे भूतभृच् च मे याधवनीय च मे वेदि च मे वरे च मे अवभ्रीत च मे स्वकाकार च मे गणकल्पन्ताम अग्ने च मे घर्म च मे अर्घ च मे सूर्य च मे प्राण च मे स्वमेध च मे पृथिवी च मे दिति च मे दिति च मे देव च मे अङ्गुली अशोकवर्यति च मे गणकल्पन्ताम व्रतं च मे ऋतव च मे दाप च मे समुद्र च मे अहोरात्रे उर्वष्टे वे बृहदरसन्धर च मे गणकल्पन्ताम एका च मे तिस्र च मे तिस्र च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पंचविंशति च मे पंचविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशत् च मे एकत्रिंशत् च मे त्रयस्त्रिंशत् च मे गणकल्पन्ताम चतस्र च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे अष्टाविंशति च मे अष्टाविंशति च मे द्वात्रिंशत् च मे द्वात्रिंशत् च मे खड्त्रिंशत् च मे खड्त्रिंशत् च मे चत्वारिंशत् च मे चत्वारिंशत् च मे चतुर्चत्वारिंशत् च मे चतुर्चत्वारिंशत् च मे अष्टाचत्वारिंशत् च मे यज्ञकल्पन्ताम त्रयवि च मे त्रयवि च मे द्वितीया च मे द्वितीयो च मे पंचावि च मे पंचावि च मे त्रिवत्सा च मे त्रिवत्सा च मे दुर्यवाट् च मे दुर्यहि च मे गणकल्पन्ताम अष्टवाच्च मे। पश्चावीजमा उज्जाचमे वशाचमारिकवाचमे विहाट् आचमे अनडवाचमे धेनचमे कल्पन्तामवाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा रपदे स्वाहा नेमङ्धाय स्वाहा मुदामे कुशिनाय स्वाहा विनकुशिने आन्धायनाय स्वाहा अन्ध्याय भवनाय स्वाहा पुनस्पदये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राणमित्राय अन्ताजीयमन ऊर्जा हे द्वा वृषय द्वा प्रजानान्दपदयाय आयुजग्नेन कल्पतां प्राणैरेण कल्पतां चक्षुरेण कल्पतां गुंश्रुतमेन कल्पतां वायुरेण कल्पतां मरणेन कल्पतां आत्मनेन कल्पतां ब्रह्मणेन कल्पतां ययोधेन कल्पतां गुंस्वरेण कल्पतां पृष्ठमेन कल्पतां जोग्योगेन कल्पतां सोम च युषरीशाम च बृहचरसन्दरञ्च स्वर्देवकर्णमृतभूं प्रजापतेः भुभजामुवेट स्वाहा। हरि ओम हरिजं वाचं प्रपद्ये मनोयुजुः प्रपद्ये सामं प्राणं प्रपद्ये चक्षुश्रोतं प्रपद्ये वागोजा सौजो मयि प्राणाभानुजन्मे चिदं चक्षुको हृदयस्य मनसो वा तृणं बृहस्पतिर्मे दधातु षण्णो भो भादो भुवनस्य स्पतिः भूर्भुवः स्वाहा। अनुचित्रा भूवधूतिस्ताब्दसकाकयशिस्ताब्दकस्वासद्योमदन्नाम दृढाचिदारुजे वसु अभिगुणासखीनाम विदाचरित्रीणाम शतं भवत्सु देवी यकया त्वन्नौद्याभिः प्रवन्दसे वृकन्न कया दोद्रिभ्या चन्द्रो विश्वस्य राजते षण्णो असुधीपते षञ्चतुष्पदे षण्णो मित्र शम्बरा षण्णो पदर्यमा षण्णेन्द्रबृहस्पते षण्णो विष्णुरुक्रमा षण्णो वादा भवदा सूर्यः षण्डाकनिकृतदेव भजन्योऽभिवर्गधुवानि प्रतिधीयताम्ब षण्ण इन्द्राग्नि भवतामवभीषन्न इन्द्रावरुणराधाव्य षण्णेन्द्राभूगणा भाजसादौ शमीन्द्रासोमा सुविधाय संयोः षण्णो देवीरभिशापबन्धुपीतै संयोर्भिर्बन्धुरस्य पृथिवीनो अभिमन्दिक्षरा निवेशनि यच्छान सर्वसर्वदाः आपोष्टामयो भुवस्तान ऊर्जे तदाधन मरणाक्षयो वशिवतमो रसुतभाजतेन उदरीमादरः तस्मारङ्गमामभूयस च जन्मतः पूजनीयादचनाय शान्तिरन्तरिं शान्तिपृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिर्सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधिर्दिगुं तस्माच्चक्षुषा सर्वाणि भूतानि समीक्षन्ताम मित्रस्याञ्चक्षुषा सर्वाणि भूतानि समीक्ष्य मित्रस्य चक्षुषा समीक्षामय धृतिगुङ्गमाचोक्ते सन्दृशि जिव्यां सञ्जयोक्ते सन्दृशि जिव्या सम्भ नमस्ते हरसे शोचिके नमस्ते अस्त्वर्चिके अन्यांस्ते अस्मत्तबन्धु हेतया पावगोभ्यस्मगुं शिवो भव नमस्ते सुविदते नमस्ते असनतिनवे नमस्ते भगवन् यदा स्वाहा समीहसे यतो यदा समीहसे ततो नुअभ्यङ्कुरुषण्णः कुरु प्रजाभ्यो भेन्न पशुभ्यः सुमित्रियान् आवो गदेह सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् द्वेष्टियञ्च अवयन्त्विग्मतक्षुर्देवैतं पुरस्ताक्षुमशतपशेम शरदा शतं जीवेम शरदा शतं शृणुयाम शरदा शतं कृपाम शरदा शतमदीयान श्याम शरदा शतं भूयस शरदा शताद हरि ओम षष्टिन इन्द्रविश्वासदिना पूका विश्ववेदा सुदिनस्तारक्षणिनो बृहस्पति धातु अम्बयः पृथिव्याम्बयः गदिगु पयोदिव्यन्तरिक्षे पयोदाः पयस्वतिः प्रतिशः सन्तु मह्यम्ब ॐ विष्णोर्राटमस्य विष्णोष्णोष्णं त्रयस्त्वा विष्णोः शौरस्य विष्णो ध्रुवमसि वैष्णवस्य वैष्णवे त्वां देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता वरदो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवतां सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भय भवेनादिवस्वं भवद्भवाय नमः। वामदेवाय नमो जयजाय नमः सुषाय नमो रुद्राय नमः कालाय नमः कल्विकर्णाय नमो बलिकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमो वरुणमनाय नमः। अघोरेभ्यो अधघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्वरुद्ररूपेभ्यः तत्पुरुषात्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामासि स्वधेते पिताय नमस्ते अस्तु मम हिगुंसे निवर्त्याम्य अन्यादाय प्रचनाय राजभोगाय सुप्रजाय सुवीर्याय ॐ विश्वान् देव सवितुर्धुरितानि परासु यद्वत्तन्नयासु ॐ द्यौः शान्तिरन्तर्जगुं शान्ति पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे गम्बायगं वदानगुं रसो यत्साम सर्वे कामे वै न मे दत्तेद नगुं रसेन विषिञ्चति। ॐ शान्तिः। शान्तिः शान्तिः सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु सर्वदा सौमङ्गल्यमस्तु। नमः पार्वती पतये हर हर महादेव। बोल वृंदावन बिहारी लाल की जय। भक्तवत्सल भगवान की जय। श्री युगल सरकार की जय। झूलन बिहारी सरकार की जय। जय जय श्री राधे। श्री अम्बेश्वर महादेव की जय। नमः पार्वती पते हर हर महादेव। बहुत बहुत धन्यवाद। जिन बंधुओं को भी वृंदावन में यमुना नदी के किनारे इस कुटिया में अभिषेक कराना हो, वो मैसेज बॉक्स में संपर्क करेंगे और इस श्रावण महीने में उनका रुद्राभिषेक संपन्न कराया जाएगा। हर हर महादेव। परमात्मा सबका कल्याण करें। जिन लोगों ने भी इस रुद्राभिषेक का दर्शन किया, उन सभी की मनोकामनाएं पूर्ण हो। बहुत बहुत धन्यवाद।